ओम श्री गुरुभ्यो नमः। हरि ओम। उभयेवा एते प्रजापतेरध्यसृज्यन्त देवाश्चासुराश्च तान्न व्यजानात् इमेण्यइते स देवानपुंसोऽनकरोत् तानभ्यशृणोत् तान् पवित्रेणापुनात् तान् परस्तात् पवित्रस्य व्यगृह्णात् ते ग्रहा अभवन् तद्ग्रहाणां ग्रहत्वं देवता वा एता यजमानस्य गृहे गृह्यन्ते यद्ग्रहाः वितिरेणं देवाः यस्यैवं विदिशेते ग्रहा गृह्यन्ते एषा वै सोमस्याहुतिः यदुपागुंशः सोमेन देवागस्तर्पयाणीति खलु वै सोमेन गजते यदुपागुंशं जहोते सोमेनैव तद्देवागस्तर्पयते यद्ग्रहान् जहोते देवा एव तद्देवान् गच्छन्ति यच्चमसान् जहोते तेनैवानुरूपेण यजमानस्सु वर्गं लोकमेते किन्वे तदग्रासीदित्याहुः यत्पात्राणि ते यं वा एतदग्रासीत् मृण्मयानि वा एतान्यासन् तैर्देवानव्यावृतमगच्छन् तैतानि दारुमयानि पात्राण्यपश्यन् तान्यकुर्वत तैर्वैते व्यावृतमगच्छन् यद्दारुमयानि पात्राणि भवन्ति व्यावृतमेव तैर्यजमानो गच्छति यानि दारुमयानि पात्राणि भवन्ति अमुमेव तैर्लोकमभिषिगते यानि मृण्मयानि इममेव तैर्लोकमभिषिगते ब्रह्मवादिनो वदन्ति काश्चतस्रस्थालीर्वायव्याः सोमग्रहणीरिते देवा वै पृश्निमदुह्रन् तस्या एते स्थना आसन् यं वै पृश्निः तामादित्या आदित्यस्थाल्या चतुष्पदः पशूनदुह्रन् यदादित्यस्थाली भवति चतुष्पद एव तया पशून् यजमाने इमान्दः तामिन्द्रोक्थ्यस्थाल्येन्द्रियमदहत् यदुक्थ्यस्थाली भवति इन्द्रियमेव तया यजमान इमान्दः तां विश्वे देवा आग्रणस्थाल्योर्जमदुह्रन् यदाग्रणस्थाली भवति ऊर्जमेव तया यजमान इमान्दः तां मनुष्या ध्रुवस्थाल्यायुरदुह्रन् यद्ध्रुवस्थाली भवति आयुरेव तया यजमान इमान्दः स्थाल्या गृह्णाते वायव्येन जुहोते तस्मादन्येन पात्रेण पशून् दहन्ते अन्येन प्रतिगृह्णन्ते अथो व्यावृतमेव तद्यजमानो गच्छति युवकं सुराममश्विना नमुचा वा सुरेशजा विपिपानाशु बृहस्पति इन्द्रं कर्म स्वावतं पुत्रमिव पितरावश्विनो भा इन्द्रावतं कर्मणा दुकुंसनाभिः यत्सुरामं विपिपश्यचिभिः सरस्वती त्वामघमन्नभीष्णात् अहाव्यज्ञः विरास्यते सृजीव घृतं चमू इव सोमः वाजसनिगं रयिमस्मे सुवीरं प्रशस्तं देहीशतं बृहन्तं यस्मिन्नश्वासऋषभासौ क्षणः वशामेषा अवसृष्टा साहुताः कीलालपे सामपृष्ठाय वेधसे हृदामतिञ्जनयचारुमग्नये नानाहि वां देवहितकुं सदामितं मासकुं सुक्षासां परमे व्योमन् सुरात्वमसि सुष्मिनी सोम एषः मामाहिगुंसि स्मायानि मा विशन् यदत्र शिष्टकुं ऋषिणः सुतस्य यदिन्द्रो अपि वच्छजीभिः अहं तदस्य मनसा शिवेन सोमकुं राजानमिह भक्षयामि द्वे श्रुति अशुनमं पितॄणाम् अहं देवानामुतमर्त्यानां ताभ्यामिदं विश्वं भुवनकुं समेते अन्तरापूर्वमपरञ्चकेतुं यस्ते देववरुणगा यत्र छन्दाः पाशः तन्त एतेनावगजे यस्ते देववरुणत्रिष्टुप्छन्दाः पाशः तन्त एतेनावगजे यस्ते देववरुणजगति छन्दाः पाशः तन्त एतेनावगजे सोमो वा एतस्य राज्यमादत्ते यो राजासन् राज्यो वा सोमेन यजते देवसुवामेतानि हवीगुंषि भवन्ति एतावन्तो वै देवानागुंसवाः त एवास्मि सवान् प्रयच्छन्ति त एनं पुनः सुवन्ते राज्याय सूराजा भवते उदस्थाद्देव्यदितिर्विश्वरूपी आयुर्यज्ञमतावधात् इन्द्राय गृह्णति भागं मित्राय वरुणाय च यं वा अग्निहोत्रे यं वा एतस्य निषेधते यस्याग्निहोत्रे निषेधते तामुत्थापयेत् उदस्थाद्देव्यदितिरिते यं वै देव्यदितिः इमामेवास्मा उत्थापयते आयुर्यज्ञपतावधादित्याः आयुरेवास्मिन् दधाते इन्द्राय गृह्णति भागं मित्राय वरुणाय चेत्याह यथा यजुरेवैतत् अवर्तिं वा एषैतस्य वा अपमानं प्रतिख्या निषेधते यस्याग्निहोत्र्युपसृष्टा निषेधते तान् दुग्ध्वा ब्राह्मणाय दद्यात् यस्यान्नन्नाद्यात् अवर्तिमेवास्मिन् वा अपमानं प्रतिमुञ्चते
दुग्ध्वा ददाति नह्यदृष्टा दक्षिणा दीयते पृथिवीं वा एतस्य पयः प्रविशति यस्याग्निहोत्रं दह्यमानग्निस्कन्दते यदद्य दुग्धं पृथ्वीमसक्ता यदौषधीरप्यसरद्यदापः पयो गृहेषु पयो अज्ञासो पयो वत्सेषु पयो अस्तु तन्मयीत्याह पय एवात्मन् गृहेषु पशुषु सत्ते अपोपसृजति अद्भिरेवैनदाप्नोति यो वै यज्ञस्यार्तेनानार्थकं सगुं सृजति उभे वै ते दर्ह्याच्छतः आर्च्छति खलु वा एतदग्निहोत्रं यद्दुह्यमानग्निस्कन्दते यद्विदुह्यात् आर्तेनानार्तिं यज्ञस्यतगुं सृजेत् तदेव यादृकीदृक् च होतव्यम् धान्यान् दुग्ध्वा पुनर्होतव्यम् अनार्तेनैवार्तिं यज्ञस्य निष्करोति यद्युद्धृतस्य स्कन्देत् यत्ततो हुत्वा पुनरेयात् यज्ञं विच्छिन्द्यात् यत्र स्कन्देत् तन्निषद्य पुनर्गृह्णीयात् यत्रैव स्कन्दते तत एवैनत् पुनर्गृह्णाति तदेव यादृक्कीदृक् च होतव्यम् अथान्यान् दुग्ध्वा पुनर्होतव्यम् अनार्तेनैवार्तिं यज्ञस्य निष्करोति विवा एतस्य यज्ञश्छिद्यते यस्याग्निहोत्रे सुश्रुते श्वान्तरा धावति रुद्रः खलु वा एषः यदग्निः यद्गामन्नुत्या वर्तयेत् रुद्राय पशूनपि दद्यात् अपशर्यजमानः स्यात् यदपोन्नतिषिञ्चेत् अनाद्यमग्नेरापः अनाद्यमाभ्यामपि दद्यात् गार्हवत्यात् भस्मादाय इदं विष्णुदाय गार्हवत्यात् भस्मादाय इदं विष्णुर्विचक्रम इति वैष्णव्यर्जाहनीयात् पुंसयन्नुद्रवेत् यज्ञो वै विष्णुः यज्ञेनैव यज्ञगुं सन्तनोति भस्मना पदमपि विपति शान्त्यै इवा एतस्याः वणीयो गार्हवत्यङ्गामयते इवा एतस्य यज्ञश्छिद्यते यस्याग्निहोत्रे शुश्रुते स्वान्तरा धावति रुद्रः खलु वा एषः यदग्निः यद्गामन्वत्या वर्तयेत् रुद्राय पशूनपि दद्यात् अपशर्यजमानः स्यात् यदपोन्वतिषिञ्चेत् अनाद्यमग्नेरापः अनाद्यमाभ्यामपि दद्यात् गार्हवत्यात् भस्मादाय गार्हवत्यात् भस्मादाय इदं विष्णुर्विचक्रम इति वैष्णव्यर्चाहवनीयात् पुंसयन्नुद्रवेत् यज्ञो वै विष्णुः यज्ञेनैव यज्ञगुं सन्तनोति भस्मना पदमपि विपति शान्त्यै इवा एतस्याः वणीयो गार्हवत्यङ्गामयते गार्हवत्याः वनीयं यस्याग्निमनुधृतगुं सूर्योऽभिनिं रोचते दर्भेण हिरण्यं प्रबध्य पुरस्ताद्धरेत् अथाग्निहोत्रं यद्धिरण्यं पुरस्ताद्धरते ज्योतिर्वै हिरण्यं ज्योतिरेवैनं पश्यन्नुद्धरते यदग्निं पूर्वं हरत्यथाग्निहोत्रम् भागधेयेनैवेनं प्रणयते ब्राह्मणार्षय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवेणं देवताभिरुद्धरते अग्निहोत्रं वसाद्यातमितो रासीत प्रथमेव हतमनुम्रियते अन्तं वा एष आत्मनो गच्छते यस्ताम्यते अन्तमेष यज्ञस्य गच्छते यस्याग्निमुद्धृतकं सूर्योऽभिनिं रोचते पुनः समन्यजहोते अन्तेनैवान्तं यज्ञस्य निष्करोति वरुणो वा एतस्य यज्ञं गृह्णाति यस्याग्निमुद्धृतकं सूर्योऽभिनिं रोचते वारुणं चरुण्यर्वभेत् तेनैव यज्ञं निष्क्रीणीते इवा एतस्याः वनीयो गार्हवत्यङ्गामयते गार्हवत्याः वनीयं यस्याग्निमुद्धृतकं सूर्योऽभ्युदयते चतुर्गृहीतमाज्यं पुरस्ताद्धरेत् अथाग्निहोत्रं यदाज्यं पुरस्ताद्धरते एतद्वा अग्नेः प्रियं धाम यदाज्यं प्रियेनैवेनं धाम्ना समर्थ्यते यदग्निं पूर्वकं हरत्यथाग्निहोत्रं भागधेयेनैवेनं प्रणयते ब्राह्मणा ऋषेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवेनं देवताभिरुद्धरते पराजीवा एतस्मै व्यच्छं ते व्यच्छते यस्याग्निमुद्धृतकं सूर्योऽभ्युदयते उषाः केतुना जुषतां यज्ञं देवेभिर्मितं देवेभ्यो मधुत्तमग्स्वाहेति प्रत्यग्निषद्याज्येन जुहुयात् प्रतीचीमेवात्मविवासयते अग्निहोत्रं वसाद्यातमितो रासीत प्रथमेव हतमनुम्रियते अन्तं वा एष आत्मनो गच्छते यस्ताम्यते अन्तमेष यज्ञस्य गच्छते यस्याग्निमुद्धृतकं सूर्योऽभ्युदयते पुनः समन्यजहोते अन्तेनैवान्तं यज्ञस्य निष्करोति
पुत्रो वा एतस्य यज्ञं गृह्णाति यस्याग्निमनुधृतकं सूर्योऽभ्युदयते मयित्रं जरुणिर्वपेत् तेनैव यज्ञं निष्क्रीणीते यस्याः हनीयेन द्वाते गार्हपत्य उद्वायेत् यदा हनीयमनुद्वाप्य गार्हपत्यं मन्थेत् विच्छिन्द्यात् भ्रातृस्मै जनयेत् यद्वै यज्ञस्य वास्तव्यं क्रियते तदनु रुद्रोपचरते यत्पूर्वमन्वपश्येत् वास्तव्यमग्निमुपाधीत रुद्रोऽस्य पशून् घातुकः स्यात् आहनीयमुद्वाप्य गार्हपत्यं मन्थेत् इतः प्रथमं यज्ञे अग्निः स्वाद्योनेरधिजातवेदाः स गायत्र्या त्रुष्टुभा जगत्या देवेभ्यो हव्यं वहतु प्रजानन्यते छन्दोभिरेवेण स्वाद्योनेः प्रतनयते गार्हपत्यं मन्थते गार्हपत्यं वा अन्वाहिताग्नेः पशवोपतिष्ठन्ते स यदुद्वायते तदनु पशवोपक्रामन्ते इषैरय्यैरमस्व सहसेद्युम्नाय ऊर्जेपत्यायेत्याह पशवो वैरैः पशूनेवास्वैरमयते सारस्वतो त्वोत्सवसमिन्धातामित्याह ऋक्सामे वै सारस्वता उत्सवो ऋक्सामाभ्यामेवैनकुं समिन्धे सम्राडसि विराडसीत्याह रसन्तरं वै सम्राट बृहद्विराट ताभ्यामेवैनकुं समिन्धे वज्रो वै चक्रं वज्रो वा एतस्य यज्ञं विच्छिन्नते यस्यानो वा रथो वान्तराग्नीयादे आहवनीयमुद्वाप्य गार्हपत्यादुद्धरेत् यदग्ने पूर्वं प्रभृतं पदगुंहिते सूर्यस्य रश्मीनन्वा तदान तत्र रयिष्ठामनुसंभरयितं सन्नसृसुमत्यावाजवत्येते पूर्वेणैवाचि यज्ञेन यज्ञमनुसन्तनोते तमग्ने सप्रथा असीत्याह अग्निः सर्वा देवताः देवताभिरेव यज्ञगुं सन्तनोते अग्नये पथिकृते प्रोडाशमष्टाकपालन्यर्वपेत् अग्निमेव पथिकृतग्स्वेन भागते येनोपधावते सेवेन यज्ञं पन्थामपि नयते अनट्वान् दक्षिणा महीह्येष समृद्ध्यै यस्य प्रातः समने सोमोऽतिरिच्यते माध्यन्दिनकुं समनं कामयमानो व्यतिरिच्यते गौर्ध्वगतिमरुतामतिथेत्वतेषु कुर्वन्ते येनास्ति वै सन्धिधीतं सन्धीव खलु वा एतद् यत्समनस्यातिरिच्यते यद्धयत्वतेषु कुर्वन्ते सन्धेशान्त्यै गायत्रगुं नाम भवति पञ्चदशस्तोमः तेनैव प्रातः समनान्नयन्ते मरुत्वतेषु कुर्वन्ते तेनैव माध्यन्दिनात्समनान्नयन्ते होतुश्चमसमनोन्नयन्ते होतानुषगुंसते मध्यत एव यज्ञगुं समादधाते यस्य माध्यन्दिने समने सोमोऽतिरिच्यते आदित्यं तृतीयसमनं कामयमानो व्यतिरिच्यते गौरीवीतं नाम भवति अतिरिक्तं वै गौरीवीतम् अतिरिक्तं यत्समनस्यातिरिच्यते अतिरिक्तस्य शान्त्यै मन्महागम् असि सूर्येति कुर्वन्ते यस्यैवादित्यस्य समनस्य कामेनातिरिच्यते तेनैवेनं कामेन समर्थयन्ते गौरीवीतं नाम भवति तेनैव माध्यन्दिनात्समनान्नयन्ते सप्तदशस्तोमः तेनैव तृतीयसमनान्नयन्ते होतश्च समनोन्नयन्ते होतानुषगुंसते मध्यत एव यज्ञगुं समादधाते यस्य तृतीयसमने सोमोऽतिरिच्येत उच्यं कुर्वेद यस्योक्षेतिरिच्येत अतिरात्रं कुर्वेद यस्यातिरात्रेतिरिच्यते तत्त्वदुष्प्रज्ञानं यजमानं वा एतत् पशव आसाह्यन्ते बृहत्साम भवति बृहद्वा इमान् लोकान् दाधार वार्हताः पशवः बृहदैवास्मै पशून् दाधार शिपिविष्टवतेषु कुर्वन्ते शिपिविष्टो वै देवानां पुष्टं पुष्ट्यैवेनकुं समर्थयन्ते होतुश्चमसमनुन्नयन्ते होतानुषगुंसते मध्यत एव यज्ञं समादधाते एकैको वै जनतायामिन्द्रः एकं वा एताविन्द्रमभिषकं सुनुतः यो द्वौ सकं सुनुतः प्रजापतिर्वा एष विदायते यद्यज्ञः तस्य ग्रामाणो दन्ताः अन्यतरं वा एते सकं सन्नुतोर्निर्वप्सते पूर्वेणोपसृत्या देवता इत्याहुः पूर्वोपसृतस्य वै श्रेयान् भवति एति मन्त्याज्यानि भवन्त्यभिषित्यै मरुत्वतेः प्रतिपदः मरुतो वै देवानामपराजितमायतनं देवानामेवापराजित आयतने तत् उभे बृहद्रसन्तरे भवतः यं वा वरथन्तरम् असौ बृहत् आभ्यामेवैनमन्तरेते वाचश्च मनसश्च प्राणाच्च पानाच्च दिवश्च पृथिव्याश्च सर्वस्माद्वित्ताद्वेद्याद् अभिवर्तो ब्रह्मसामं भवति सुवर्गस्य लोकस्याभिवृत्यै अभिजिद्भवति सुवर्गस्य लोकस्याभिजित्यै विश्वजिद्भवति विश्वस्थितित्यै यस्य भूयागुंसो यज्ञकृतव इत्याहो स देवतावृङ्क्तैते यद्यग्निष्टामस्वामः परस्तात् स्यात् क्षङ्कुर्वेद यद्युक्ष्य स्यात् अतिरात्रं कुर्वेद यज्ञकृतभिरेवास्य देवतावृङ्क्त यो वै छन्दोभिरभिभवति रसगुं सुन्नतोरभिभवति संवेषायत्वोपवेषायत्वेत्याह छन्दागुंसि वै संवेष उपवेशः छन्दोभिरेवास्य छन्दागस्य विभवति इष्टर्गो वा ऋत्विजामध्वर्योः इष्टर्गः खलु वै पूर्वोष्टुः क्षीयते प्राणापानो मृत्योर्मापातमित्याह प्राणापानयोरेव श्रगते प्राणापानो मामाहासिष्टमित्याह
नैनं पुरायुषः प्राणापानो च हितः आर्तिं वा एते नियन्ते येषां दीक्षितानां प्रमीयते तञ्यदवर्ज्ययोः क्रूरकृतां वेषां लोकस्यात् आयुरे आहरदहेति ब्रूयात् तन्दक्षिणतो वेद्यै निधाय सर्पराज्ञ्या ऋग्भिस्तयोः यं वै सर्पतो राज्ञे अस्या एवैनं परिददते व्यर्थं तदित्याहुः यत् स्तुतमननुषस्तमिते होता प्रथमः प्राचीना वीतिमार्जालीयं परीयात् यामीरनुब्रुवन् सर्पराज्ञीनां कीर्तयेत् उभयोरेवैनं लोकयोः परिददते अथो ध्रुवन्त्येवैनम् अथोऽन्येवास्मै ज्ञोत त्रिः पर्यन्ते त्रयैमे लोकाः एभ्येवैनं लोकेभ्यो ध्रुवते त्रिः पुनः पर्यन्ते षट्सम्पद्यन्ते षड्वा ऋतवः ऋतुभिरेवैनं ध्रुवते अग्नायोगं शुभवस इति प्रतिपदं कुर्वीरन् रसन्तरसामैषाकं सोमः स्यात् आयुरेवात्मं दधते अथोपाप्मानमेव विजहतोयन्ते असर्यं वा एतस्माद्वर्णं कृत्वा पशवो वीर्यमपक्रामन्ते यस्य यूपो विरोहते त्वाष्ट्रं बहुरूपमालभेत दृष्टा वै रूपाणामीशे एव रूपाणामीशे सोऽस्मिन् पशोन् वीर्यं यच्छते तस्मात् पशवो वीर्यमपक्रामन्ते आर्तिं वा एते नियन्ते येषां दीक्षितानामग्निरुद्वायते यदा हवनीय उद्वायेत् यत्तमुन्थेत् विच्छिन्द्यात् भ्रातृस्मै जनयेत् यदा हवनीय उद्वायेत् आग्नेध्रादुद्धरेत् यदाग्नेध्र उद्वायेत् गार्हवत्यादुद्धरेत् यद्गार्हवत्य उद्वायेत् अत एव पुनर्मन्थेत् अत्र वापसि निलयते यत्र खलवेनलेनमुत्तमं पश्यन्ते तेनमिच्छन्ते यस्मात्तारोरुद्वायेत् तस्यारणे कुर्यात् कृमुकमपि कुर्यात् एषा वा अग्नेः प्रियातनोः यत्कृमुकः प्रियैवेनं तनुवा समर्थयन्ते प्रियैवेनं तनुवा समर्थयते गार्हवत्यं मन्थते गार्हवत्यो वा अग्नेर्योनिः स्वादेवैनयोनेर्जरयते नास्मै भ्रातृव्यञ्जनयते यस्य सोमोपदश्चेत् सुवर्णकं हिरण्यं द्वेधा विच्छिद्य ऋचेषेण्यता धूनुयात् जुहूयादन्यत सोममेवाभिषृणोते सोमं जहोते सोमस्य वा अभिषूयमानस्य प्रियातनोरुदक्रामत तत्सुवर्णकं हिरण्यमभवत् यत्सुवर्णकं हिरण्यं कुर्वन्ते प्रियैवेनं तनुवा समर्थयन्ते यस्याक्रीतकं सोममपहरेयोः क्रीडीयादेव सैव ततः प्रायश्चित्तिः यस्य क्रीतमुपहरेयोः आधारागुष्ठफाल्गुणानि चाभिषृणुयात् गायत्रीयुगं सोममाहरत तस्य योगं परापतत त आधारा अभवन् इन्द्रो वृत्रमहन् तस्य वल्कः परापतत तानि फाल्गुनान्यभवन् पशवो वै फाल्गुनानि पशवः सोमो राजा यदाधारागुष्ठफाल्गुनानि चाभिषृणोते सोममेव राजानमभिषृणोते श्रुतेन प्रातः समने श्रेणीयात् तद्धुना मध्यन्दिने नीतमिश्रेण तृतीयसमने अग्निष्टोमः सोमस्यात्र सन्तरसामा एवर्तुजो भृता स्युः तेन याजयेयुः एकाङ्गां दक्षिणां दद्यात्तेभ्येव पुनः सोमं गृह्णीयात् यज्ञेनैव तद्यज्ञमिच्छते सैव ततः प्रायश्चित्तिः सर्वाभ्यो वा एष देवताभ्यः सर्वेभ्यः पृष्ठेभ्यः आत्मानमाकुरते यस्सत्राया कुरते एतावान् खलु वै पुरुषः यावदस्य वित्तं सर्ववेदसेन यजेत सर्वपृष्ठोऽस्य सोमः स्यात् सर्वाभ्येव देवताभ्यः सर्वेभ्यः पृष्ठेभ्यः आत्मानं निष्क्रीणीते अवमानस्सुवर्जनः पवित्रेण विचर्षणे यः पोता स पुनातमा पुनन्तु महादेव जनाः पुनन्तु मनवोधिया पुनन्तु विश्वायवः जातवेदः पवित्रवत् पवित्रेण गुणाहिमा शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतो कुम्भृणो यत्ते पवित्रमर्चिषे अग्ने विततमन्तरा ब्रह्मतेन पुणीमहे उभाभ्यां देवदविदः पवित्रेण समेन च इदं ब्रह्म पुणीमहे वैषुदेवी पुनती देव्यागात् यस्यैव क्वीस्तनो वीतपृष्ठाः तया मदन्तस्सु समाद्य वयग्रस्यामपतयोर्हीनां वैश्वानरो रश्मिभिर्मा पुनातो पातः प्राणेन शिरोमयो भूः त्या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञेन पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवन्मभिः अग्ने दक्षैः पुनाहिमा तेन देवा पुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुणीमहे यः पावमाने रध्यते ऋषिभिः संहृतकुम्रसं सर्वकुंसभूतमश्नाते सुदितं मातरिष्णुना पावमानेर्योध्यते ऋषिभिः संहृतकुम्रसं तस्मै सरस्वती गृहे क्षीरकुं सर्पिर्मधोदकं पावमाने स्वस्त्येनेः सुदुघाहि पयस्वतीः ऋषिभिः संहृतवर्धः ब्राह्मणेष्वमृतकुं हितं पावमानेर्दिशन्तु नः इमल्लोकमथो अमं कामान् समर्थयन्तु नः देवैः समाभृताः पावमाने स्वस्तेनेः सुदुघाहि कृतश्रुतः ऋषिभिः संहृतवर्धः
ब्राह्मणेषु मृतगुंहितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रसारेण अवमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगुंभिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुणेमः इन्द्रस्तु नीति सह मा पुनातो सोमस्तुत्या वरुणस्तमीत्या यमो राजा प्रमनः पुनातु मा जातवेदा मूर्जयन्त्या पुनातो प्रजा वै सत्रमास ततपस्तप्यमाना अजुःपतिः देवा अपश्यञ्चमसंहृतस्य पूर्णग्रसुधां तं बोधिष्ठन्तमजहवः तेनार्धमासोर्जमवारुन्धत तस्मादर्धमासे देवा युज्यन्ते पितरो पश्यञ्चमसंहृतस्य पूर्णग्रस्वधां तमुपोदतिष्ठन्तमजहवः तेन मास्योर्जमवारुन्धत तस्मान्मासे पितृभ्यः क्रियते मनुष्या अपश्यञ्चमसंहृतस्य पूर्णग्रस्वधां तमुपोदतिष्ठन्तमजहवः तेन द्वयीमोर्जमवारुन्धत तस्माद्विरह्नो मनुष्येभ्योपक्रियते प्रातश्च सायञ्च पशवो पश्यञ्चमसंहृतस्य पूर्णग्रस्वधां तमुपोदतिष्ठन्तमजहवः तेन त्रयीमूर्जमवारुन्धत तस्मात् त्रिरह्नः पशवः प्रेरते प्रातःसङ्गवे सायम् असुरा अपश्यञ्चमसंहृतस्य पूर्णग्रस्वधां तमुपोदतिष्ठन्तमजहवः तेन संवत्सर ऊर्जमवारुन्धत ते देवा अमन्यन्त अमीवा इदमभूवन् यद्वयग्स्मयते त एतानि चातुर्मास्यान्यपश्यन् तानि निरवपन् तैरेवैषां तामूर्जमवृन्धत तो देवा अभवन् परासुराः यद्यजते यामेव देवा ऊर्जमवारुन्धत तान् तेनावरुन्धे यत्पितृभ्यः करोति यामेव पितर ऊर्जमवारुन्धत तां तेनावरुन्धे यदा वसथेन्नगं हरन्ति यामेव मनुष्या ऊर्जमवारुन्धत तां तेनावरुन्धे यद्दक्षिणां ददाति यामेव पशव ऊर्जमवारुन्धत तां तेनावरुन्धे इच्छातुर्मास्यैर्यजते यामेवासुरा ऊर्जमवारुन्धत तां तेनावरुन्धे भवत्यात्मना परास्य भ्रातृव्यो भवति विराजो वा एषा विक्रान्तिः यच्चातुर्मास्यानि वैश्वदेवेनास्मिन् लोके प्रत्यतिष्ठित वरुणप्रकाशैरन्तरिक्षे साकमेधैरमुष्मिन् लोके एषः त्वा वै तत्सर्वं भवति एवं विद्वागश्चातुर्मास्यैर्यजते अग्निर्वा संवत्सरः आदित्यः परिवत्सरः चन्द्रमा इदावत्सरः वायुरनुवत्सरः यद्वैश्वदेवेन यजते अग्निमेव तत्संवत्सरमाप्नोति तस्माद्वैश्वदेवेन यजमानः संवत्सरेणागस्वस्तिमाशास्तीत्याशासेत यद्वर्णप्रकाशैर्यजते आदित्यमेव तत्परिवत्सरमाप्नोति तस्माद्वर्णप्रकाशैर्यजमानः परिवत्सरेणागस्वस्तिमाशास्तीत्याशासेत यत्साकमेधैर्यजते चन्द्रमसमेव तिथिदावत्सरमाप्नोति तस्मात्साकमेधैर्यजमानः इदावत्सरेणागस्वस्तिमाशास्तीत्याशासेत यत्पितृयज्ञेन यजते देवानेव तदन्ववस्यते अथवा अस्य वायुश्चानुवत्सरश्चाप्रीता उच्छिष्येते यच्छुनाशीरीयेण यजते वायुमेव तदनुवत्सरमाप्नोति तस्माच्छुनाशीरीयेण यजमानः अनुवत्सरेणागस्वस्तिमाशास्तीत्याशासेत संवत्सरं वा एष ईप्सतीत्याहो यश्चातुर्मास्यैर्यजते इति एषा त्वयि संवत्सरमाप्नोति एवं विद्वागश्चातुर्मास्यैर्यजते विश्वे देवाः समयजन्त तेऽग्निमेवायजन्त ते तं लोकमुजयन् यस्मिन्नग्निः यद्वैश्वदेवेन यजते एतमेव लोकं जयते यस्मिन्नग्निः अग्निरेव सायुज्युम्पयते यदा वैश्वदेवेन यजते अथ संवत्सरस्य गृहपतिमाप्नोति यदा संवत्सरस्य गृहपतिमाप्नोति अथ सहस्रयाजिनमाप्नोति यदा सहस्रयाजिनमाप्नोति अथ गृहमेधिनमाप्नोति यदा गृहमेधिनमाप्नोति अथ अग्निर्भवति यदा अग्निर्भवति अथ गौर्भवति एषा वै वैश्वदेवस्य मात्रा एतद्वा एतेषामवम् अतो वा उत्तराणि श्रेयागुंसि भवन्ति यद्विश्वे देवाः समयजन्त तद्वैश्वदेवस्य वैश्वदेवत्वम् अथादित्यो वरुणगुं राजानं वर्णप्रकाशैर्यजत स एतं लोकमजयत् यस्मिन्नादित्यः यद्वर्णप्रकाशैर्यजते एतमेव लोकं जयते यस्मिन्नादित्यः आदित्यस्यैव सायुज्युम्पयते यदादित्यो वरुणगुं राजानं वर्णप्रकाशैर्यजत तद्वर्णप्रकाशानां वर्णप्रकाशत्वम् अथ सोमो राजा छन्दागुंसिदागमेधैर्यजत स एतं लोकमजयत् यस्मिग्श्चन्द्रमा विभाते यत्साकमेधैर्यजते एतमेव लोकं जयते यस्मिग्श्चन्द्रमा विभाते चन्द्रमसमेव सायुज्यमुपैते चन्द्रमसमेव सायुज्यमुपैते चन्द्रमस एव सायुज्यमुपैते सोमो वै चन्द्रमाः एषा ते साक्षात् सोमं भक्षयते एवं विद्वान् साकमेधैर्यजते यत् सोमश्च राजा छन्दागुंसि च समेधन्त तत्
यत्सोमश्च राजा छन्दागुंसि च समेधन्त तत्स्वागमेधानागुंसागमेधत्वम् अथर्तवः पितरः प्रजापतिं पितरं पितृयज्ञेन आयजन्त तयतं लोकमजयन् यस्मिन् ऋतवः यत्पितृयज्ञेन यजते एतमेव लोकं जयते यस्मिन् ऋतवः ऋतूनामेव सायुज्यमुपैते यदृतवः पितरः प्रजापतिं पितरं पितृयज्ञेन आयजन्त तत्पितृयज्ञस्य पितृयज्ञत्वम् अथौषधे इमं देवं त्र्यम्बकैरेजन्त प्रथेमहीते अथो वैताः प्रथुन्त एवं विद्वागस्त्र्यम्बकैर्यजते प्रथते प्रजया पशुभिः प्रथते प्रजया पशुभिः अथवा वायुः परमेष्ठिनगुंषणासीरीयेण यजत स एतं लोकमजयत यस्मिन् वायुः यच्छुणासीरीयेण यजते एतमेव लोकं जयते यस्मिन् वायोरेव सायुज्यमुपैते ब्रह्मवादिनो वदन्ते प्रजाधर्मास्य याजीमीयता न प्रमीयता यदि जीवन्वा एष ऋतूनप्यते यदि वसन्तः प्रमीयते वसन्तो भवति यदि ग्रीष्मे ग्रीष्मः यदि वर्षासु वर्षाः यदि शरदि शरद यदि हेमन् हेमन्तः ऋतुर्भूत्वा संवत्सरमप्यते संवत्सरः प्रजापतिः प्रजापतिर्वावेशः उभये वावेशः हरिः ओम्।